तत्र एवमस्ति मया उक्तम् अहं तदेव वदन् आसम् किमस्ति धर्मे अर्थे याभ्यः प्रवृत्तिभ्यः ये प्रत्ययाः वक्ष्यन्ते धर्मार्थे यदा इदानीं समूहार्थः चलति एवमेव धर्मार्थेऽपि प्रत्ययाः भवन्ति अग्रे तर्हि याभ्यः प्रवृत्तिभ्यः येभ्यः प्रातिपदिकेभ्यः ये प्रत्ययाः अग्रे धर्मार्थे वक्ष्यन्ते अग्रिमसूत्रेषु ते सर्वे प्रत्ययाः ताभ्यः प्रकृतिभ्यः ताभ्यः एवं तेभ्यः एव प्रातिपदिकेभ्यः समूहार्थे स्युः इत्यर्थः ते प्रत्ययाः धर्मार्थक प्रत्ययाः येभ्यः प्रकृतिभ्यः विधीयन्ते याभ्यः प्रकृतिभ्यः विधीयन्ते ताभ्यः ते प्रत्ययाः कस्मिन् अर्थे भी भवति समूहार्थे भी भवति इत्यर्थः इत्युक्ते धर्मार्थे भी भवति समूहार्थे भी भवति इति तस्य आशयः तत्र एतस्य आधारः नाम तत्र वस्तुतः एतद् अतिदेशवार्तिकमस्ति अतिदेशः क्रियते अर्थात् धर्मवत् इति अतिदेशः क्रियते अत्र धर्म इव इवार्थे वति प्रत्ययः तत्र इवार्थे वति प्रत्ययः धर्मवत् अत्र किमस्ति तत्र एक अतिदेशः अस्ति कस्य अतिदेशः अस्ति चरण धर्म आम्नाययोः इति एकं वार्तिकमपि अस्ति चरण धर्म आम्नाययोः इति तद् कुत्र आगतं गोत्रचरणाद् वुञ् इति एकं सूत्रमस्ति गोत्रचरणाद् वुञ् तस्मिन् सूत्रे चरणधर्माम्नाययोः इति एकं वार्तिकं गोत्रचरणाद् वुञ् इति सूत्रे किं वार्तिकं चरणधर्म आम्नाययोः इति वार्तिकम् तत्र धर्मार्थे चरणवाजी प्रत्ययानां विधानम् इति तत्र किञ्चित् अग्रे आगच्छति अग्रे वयं पठामः तत्सर्वम् आगच्छति अहं केवलं सूचनानिमित्तम् उक्तवान् अग्रे भविष्यति तर्हि तत्रैव मनोरमायामपि अस्ति भवन्तः द्रष्टुं शक्नुवन्ति कठानां समूहः इति विग्रहः गोत्रचरणाद् वुञ् इति धर्मे वक्ष्यमाणो वुञ् समूहेऽपि भवति इत्यर्थः गोत्रचरणात् वुञ् तद् गोत्रस्य धर्मः चरण धर्मः इत्यर्थे अस्ति वुञ् परन्तु धर्मार्थे यः प्रत्ययः भवति सः प्रत्ययः तस्मादेव प्रातिपदिकात् समूहार्थे अपि भवति इत्यर्थः सो कठानां समूहः इति काठकम् कृष्णयजुर्वेदान्तर्गत कठनामकचरणं तस्य ये अध्येतारः सन्ति तेषां समूहः इति काठकम् इति शब्दस्य अर्थः काठकम् इत्युक्ते किमस्ति कृष्णयजुर्वेदः तदन्तर्गत कठनामचरणं तस्य अध्ययनं ये कुर्वन्ति तस्य अध्येतारः तेषां समूहः काठकम् इति काठकम् अध्येतॄणां समूहः कठ अध्येतॄणां समूहः इत्यर्थः काठकम् इति तर्हि कथं भवति कठशब्दात् गोत्रचरणात् वुञ् इति तत्र धर्मार्थे यः वुञ् प्रत्ययः सः वुञ् प्रत्ययः चरणेभ्यो धर्मवत् इति सूत्रेण समूहार्थेऽपि भवति गोत्रचरणाद् वुञ् इति वुञ् प्रत्ययः केन सूत्रेण चरणेभ्यो धर्मवत् इति सूत्रेण समूहार्थेऽपि विधीयते
तर्हि समूहार्थे अत्र वुञ् प्रत्ययः कठ वुञ् ञकारस्य इत्संज्ञा लोपः कठ वु युवोरनाकौ इति पूर्वं पठितमस्माभिः युवोरनाकौ इति सूत्रेण अक आदेशः अक आदेशः अक आदेशः तर्हि किं भवति कठ अक कठ अक आदिवृद्धि काठ अक यस्य काठ अक यस्य इति च इति सूत्रेण अकारलोपः काठ अक काठक काठक सुप्रत्यये अमादेशे पूर्वरूपे काठकम् इति अस्ति अग्रिमः शब्दः छान्दोग्यम् इति शब्दः छान्दोग्यम् छान्दोग्यम् इत्युक्ते किमस्ति छान्दोग्यम् इत्युक्ते अत्रापि एवमेवम् अस्ति किं सामवेदे ये मन्त्राः भवन्ति तेषां ये गानं कुर्वन्ति तेषां समूहः छान्दोग्यम् इति अस्ति छान्दोगाः सामशाखिनः तेषां समूहः इति विग्रहः अत्र पश्यतु अत्र किं भवति छान्दोगाः सामशाखिनः सामवेदे अस्ति छान्दोगाः सामशाखिनः तेषां समूहः इति विग्रहः तर्हि अत्र कः प्रत्ययः भवति इति चेत् तत् सर्वम् एते सर्वे प्रत्ययाः अग्रे वक्ष्यन्ते कारणं तत्र तस्य अतिदेशः अत्र अस्ति पश्यतु छन्दोगौक्तिक याज्ञिक वृचनटात् ञः इति सूत्रमस्ति तेन ञ प्रत्ययः भवति अयं प्रत्ययः धर्मे वक्ष्यमाणः ञः समूहेपि भवति तदुक्तं धर्मार्थे वक्ष्यमाणाः प्रत्ययाः अत्र समूहार्थे भवन्ति तर्हि अत्र छन्दोगशब्दात् ञ प्रत्ययः भवति ञ कारणम् अयम् इदं सूत्रं किमस्ति छन्दोगौक्तिक याज्ञिक बहुवचनटात् ञः इति सूत्रं तेन सूत्रेण ञ प्रत्ययः तर्हि छन्दोग ञ ञ इत्यस्य संज्ञालोपः ञकारस्य तर्हि छन्दोग य यस्य इति च इति अकारलोपः छन्दोग य आदिवृद्धि छान्दोग य छान्दोग्य छान्दोग्य इति अभवत् सुप्रत्यये ऋत्वे सुप्रत्यये पूर्व अमादेशे पूर्वरूपे छान्दोग्यम् इति रूपम् अग्रिमं सूत्रं किमस्ति अचित्त हस्तिधेनोष्ठक् अचित्त हस्तिधेनोष्ठक् इति ठक् प्रत्यय विधायकं सूत्रं ठक् प्रत्यय विधायकं सूत्रम् अचित्त हस्तिधेनोः ठक् इति द्विपदं सूत्रम् अचित्त हस्तिधेनोः ठक् इति द्विपदं सूत्रं भवति अचित्ताः इत्युक्ते अप्राणिनः इत्यर्थः अचित्ताः इत्युक्ते अप्राणिनः अचित्ताः अप्राणिनः तद्वाजिभ्यः इति पुनः हस्तिशब्दात् धेनुशब्दात् च अर्थात् प्रथमं तु अप्राणिनः प्राणिभिन्न
वाचकेभ्यः शब्देभ्यः प्राणिभिन्न तदेव अचित्ताः यस्य चित्तं नास्ति अचित्ताः इत्युक्ते चित्तरहिताः नाम अप्राणिनः प्राणिनां चित्तं भवति प्राणिभिन्न इदानीं चित्तं न भवति अचित्ताः इति शब्दस्य अप्राणिनः तर्हि प्राणि इतर शब्दः अनन्तरं तद्वाचिभ्यः पुनः हस्तिशब्दात् धेनुशब्दात् च समूहे अर्थे ठक् स्यात् इत्यर्थः मनोरमायाम् अर्थः पूर्णतया दत्तः अचित्ताः अप्राणिनः तद्वाचिभ्यः हस्तिशब्दात् धेनुशब्दात् च समूहे ठक् स्यात् इत्यर्थः सक्तुकं साक्तुकम् इति उदाहरणं साक्तुकं साक्तुकम् इत्युक्ते किमस्ति सक्तूनां समूहः सक्तूनां समूहः इति विग्रहः सक्तूनां समूहः सक्तु यदा सक्तु इति किमपि अस्ति खलु सक्तु इति चूर्णं भवति तदा तस्य समूहः इति साक्तुकं साक्तुकं भवति सक्तूनां समूहः तत्र इषु सुक्तान्तात् कः इति उकः परत्वात् किं भवति तत्र ठस्य कप् प्रत्ययः भवति ठस्य इक न भवति तत्र अन्ते सक्तु क अस्ति खलु अन्ते सक्तु इति तत्र किं भवति सक्तु ठ इषु सुक्तान्तात् तान्तमस्ति इषु सुक्तान्तात् कः इति क भवति ठस्य स्थाने तर्हि सक्तु क ठ इत्यस्य स्थाने क भवति तर्हि सक्तु क आदिवृद्धि साक्तुक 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 सुप्रत्यये अमादेशे पूर्वरूपे साक्तुकम् गजानां समूहः गजदा भवति हस्तीनां समूहः हस्तिता न भवति हस्तीनां समूहः हास्तिकं भवति अर्थः समानः गजः अपि हस्ति इति समानः परन्तु गजानां समूहस्य गजता इति शब्दः हस्तीनां समूहः हास्तिकम् इति अस्ति हास्तिकम् हस्तीनां समूहः इति ठक् प्रत्ययः तत्र इकादेशः ठस्य इकः इति हस्ति हस्ति ठक् ककारः इत हस्ति ठ ठस्य इकः इति इकादेशः हस्ति इक किति च इति आदिवृद्धि हास्ति इक इति च इति इकारलोपः हास्त इक हास्तिक सुप्रत्ययमादेशे पूर्वरूपे हास्तिकम् इति रूपं हास्तिकम् हस्ति ठक् प्रक्रिया सुपरिचिता प्रक्रिया विशेषतया वक्तव्यं नास्ति जानन्ति भवन्तः धैनुकम् इति शब्दः धैनुकम् धेनूनां समूहः धैनुकम् धेनूनां समूहः उकः अस्ति उक् अस्ति अन्ते उकारः धैनुकम् इति तर्हि तत्र किं भवति उ अस्ति इति कृत्वा इषु सुत्कान्तात् इति तत्र किं भवति धेनुशब्दः धेनुशब्दात् ठक् धेनुशब्दात् ठक् तत्र उकः परत्वात् किं भवति ठस्य कः उकः परत्वात् इषु सुत्कान्तात् कः इषु सुत्कान्तात् कः इति सूत्रेण तत्र ठस्य क भवति ठस्य क भवति आदिवृद्धि धे आसीत् पूर्वं थै भवति थैनु धेनु आसीत् धैनु भवति तर्हि धैनुक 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 सुप्रत्यये अमादेशे पूर्वरूपे धैनुक
अग्रिमं सूत्रं केश अश्वाभ्यां यञ्छौ अन्यतरस्याम् इति सूत्रम्। केश अश्वाभ्यां शब्दद्वयं, केश शब्दः अश्व शब्दः, प्रत्ययद्वयं यञ् च यथासंख्यम अनुदेशः समानाम् इति करणीयम्। यथासंख्यम अनुदेशः समानाम् इत्युक्ते केश शब्दाद् विकल्पेन यञ् प्रत्ययः भवति, अश्व शब्दाद् विकल्पेन छ प्रत्ययः भवति इत्यर्थः। केश अश्वाभ्यां यञ् छौ अन्यतरस्यां वैकल्पिकम्। केशाद् यञ् वा अश्वाद् छो वा इत्यर्थः। किमस्ति? केशशब्दाद् यञ् विकल्पेन अश्वशब्दाद् छो वा। यदि वैकल्पिकं, यदि केशशब्दाद् यञ् प्रत्ययः नास्ति चेत् केशाद् यञ् अभावे अचित्तधेनो अचित्तहस्तिधेनोष्ठक् इति सूत्रेण ठक् प्रत्ययः भवति। किं भवति? केशशब्दाद् यञ् अभावे, अभावपक्षे वैकल्पिकमस्ति यञ्, यञ् अभावपक्षे अचित्तहस्तिधेनोष्ठक् इति ठक् इत्युक्ते केशशब्दाद् इदानीं प्रत्ययद्वयं भवति। किं किं? केशशब्दाद् एकं तु यञ्, अपरं तु ठक् इति प्रत्ययद्वयम्। अनन्तरम् एतस्मात् कस्मात् अस्माकम् अपरशब्दः अश्वशब्दः। अश्वशब्दात् किं भवति? एकं तु छ प्रत्ययः भवति, एकं तु छ प्रत्ययः भवति, छ अभावे सस्य समूहः इति अण्, अण् प्रत्ययः। छ प्रत्ययः अपि भवति, अण् प्रत्ययः अपि भवति। इत्युक्ते केशशब्दाद् यञ् प्रत्ययः अपि भवितुमर्हति, ठक् प्रत्ययः अपि भवति। अश्वशब्दाद् छ प्रत्ययः भवति, अण् प्रत्ययः भवति इति। तेन कारणेन एकैकस्मात् शब्दाद् रूपद्वयं। केशशब्दाद् कैश्यं, कैशिकम्, अश्वशब्दाद् अश्वीयम्, आश्वम् इति। केशानां समूहः इति अर्थः। केशानां समूहः इत्यर्थे प्रथमं केशशब्दाद् यञ् प्रत्ययः। केश या ङित् आदिवृद्धि, कैश या यस्येति च इति अकारलोपः, कैश या कैश्य सुप्रत्ययरूपे विसर्ग अमादेशे पूर्वरूपे कैश्यम् इति रूपं भवति। कैश्यम् इति एकं रूपम्। केशशब्दाद् यदि यञभावपक्षे ठक् प्रत्ययः भवति, ठक्, तर्हि केश ठक् कित्, ठकारस्य इक आदेशः, केश इक आदिवृद्धि कैश इक यस्येति च इति अकारलोपः कैश इक कैशिक सुप्रत्ययमादेशे पूर्वरूपे कैशिकम् इति रूपम्। एवमेव अश्वशब्दाद् प्रथमं छ प्रत्ययः, अश्वाच्छ आदि अश्वाच्छ छ प्रत्ययस्य ई आदेशः, अश्व ईय यस्येति च इति सूत्रेण अकारलोपः, अश्व ईय अश्वीय सुप्रत्यये अमादेशे पूर्वरूपे अश्वीयम्, अश्वानां समूहः इति, अश्वानां समूहः इति अश्वीयम्। यदि तत्र छ प्रत्ययः नास्ति विकल्पे तर्हि अण् प्रत्ययः, अश्व अण् आदिवृद्धि आश्वा आ यस्येति च इति अकारलोपः
आश्व अ आश्व सुप्रत्यये अमादेशे पूर्वरूपे आश्वम् इति रूपम्। इति रूपद्वयम्। पश्यतु किं किमस्ति। केश अश्वाभ्यां यञ्छौ अन्यतरस्याम् इति सूत्रम्। पक्षे ठगणौ ठक् अण् कैश्यं कैशिकम् अश्वीयम् अश्वम् इति अस्ति। तस्य समूहः इति विषयः अनुवर्तते। पाशादिभ्यो यः गलघोरथादिति कियत्पर्यन्तं गच्छति इनित्रकट्यजश्च इति पर्यन्तम्। इनित्यकट्यजश्च वयं पूर्वमेव उक्तवन्तः। इनित्यकट्यजश्च इति सूत्रपर्यन्तं तस्य समूहः इत्यस्य अधिकारः चलति इति। इतोपि सूत्रत्रयं। तदनन्तरं पुनः देशवाचकानां विषये तदस्य देशः इति अपरविषयः आरभते। तर्हि वयम् अहं पश्यामि इदानीं